ओम हम हनुमते नमः। अथ श्री हनुमान स्तोत्र शतनाम स्तोत्रम्। आंजनेयो महावीरो हनुमान मारुतात्मजः तत्त्वज्ञान प्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेता सर्वमाया विभञ्जनः सर्वबन्ध विमुक्ता च रक्षो विधुवंशकारकः परविद्या परिहारा परशौर्य विनाशनः परमंत्र निराकर्ता परयंत्र प्रभेदकः सर्वग्रह विनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वारसन्नद्ध लम्ब्यमानसुखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खला बन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभा पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकावो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुः महात्मा भक्तवत्सलः सञ्जीवनन् गाहर्ता शुचिर्वाग्मीदृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवा इन्द्रजित्प्रहृतामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेता सर्वमाया विभञ्जनः सर्वबन्धविमुक्ता च रक्षो विधुवंशकारकः परविद्या परिहारा परशौर्य विनाशनः परमंत्र निराकर्ता परयंत्र प्रभेदकः सर्वग्रह विनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः
पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वारसन्नद्ध लम्ब्यमानसुखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खला बन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकावो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुः महात्मा भक्तवत्सलः सञ्जीवनन् गाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवा इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात् श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विधुवंशकारकः परविद्यापरिहारा परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वारसन्नद्ध लम्ब्यमानसुखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च
श्रृंखला बंधमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अंजनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभा पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कवलीकृतमार्ताण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकावो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धु महात्मा भक्तवत्सलः सञ्जीवनन् गाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवा इन्द्रजित्प्रयतामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात् श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विधुवंशकारकः परविद्यापरिहारा परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वारसन्नद्ध लम्ब्यमानसुखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च श्रृङ्खला बन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अंजनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभा पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो
लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकावो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुः महात्मा भक्तवत्सलः सञ्जीवनन् गाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनु हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवा इन्द्रजित् प्रयतामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात् श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विधुवंशकारकः परविद्यापरिहारा परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वारसन्नद्ध लम्ब्यमानसुखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खला बन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकारी विघातकः अक्षहन्ता काञ्चनाभा पञ्चवक्त्रो महातपाः लङ्किणीभञ्जना श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकावो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुः महात्मा भक्तवत्सलः सञ्जीवनन् गाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनु हरिमर्कटमर्कटः
दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवा इन्द्रजित् प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवाधुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं य पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विधुवंशकारकः परविद्यापरिहारा परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वारसन्नद्ध लम्ब्यमानसुखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खला बन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभा पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकावो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवनन् गाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवा इन्द्रजित् प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवाधुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं य पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्।
श्री हनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विधुवंशकारकः परविद्यापरिहारा परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वारसन्नद्ध लम्ब्यमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खला बन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभा पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकावो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवनन् गाहर्ता शुचिर्वाग्मीदृढवृतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवा इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात् श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विधुवंशकारकः परविद्यापरिहारा परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः
पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वा विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वारसन्नद्ध लम्ब्यमानसुखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च श्रृङ्खला बन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभा पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकावो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धु महात्मा भक्तवत्सलः सञ्जीवनन् गाहर्ता शुचिर्वाग्मीदृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवा इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं य पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात् श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विधुवंशकारकः परविद्यापरिहारा परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वा विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वारसन्नद्ध लम्ब्यमानसुखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च
श्रृंखला बंधमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरी सुतः सीता शोक निवारकः अंजना गर्भ संभूतो वालार्क सदृशाननः विभीषण प्रियकरो दशग्रीव कुलान्तकः लक्ष्मण प्राणदाता च वज्रकायो महाद्युतिः चिरंजीवी राम भक्तो दैत्यकारी विघातकः अक्षहंता कांचनाभा पंचवक्त्रो महातपा लंकिणी भंजना श्रीमान सिंहिका प्राण भंजनः गंधमादन शैलस्थो लंकापुरविदाहकः सुग्रीव सचिवो धीरः सूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कवलीकृतमार्ताण्ड मण्डलो विजितेन्द्रियः राम सुग्रीव संधाता महिरावणमर्दनः स्फटिकावो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धु महात्मा भक्तवत्सलः सञ्जीवनन गाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवा इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवाधुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं य पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात् श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विधुवंशकारकः परविद्यापरिहारा परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वारसन्नद्ध लम्ब्यमानसुखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च श्रृङ्खला बन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरी सुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरंजीवी राम भक्तो दैत्यकारी विघातकः अक्षहंता कांचनाभा पंचवक्त्रो महातपा लंकिणी भंजना श्रीमान सिंहिका प्राण भंजनः गंधमादन शैलस्थो लंकापुरविदाहकः
सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकावो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवनन् गाहर्ता शुचिर्वाग्मी दृढवृतः कालनेमी प्रमथनु हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवा इन्द्रजित् प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात् श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विधुवंशकारकः परविद्यापरिहारा परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वारसन्नद्ध लम्ब्यमानसुखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च श्रृङ्खला बन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभा पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकावो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवनन् गाहर्ता शुचिर्वाग्मी दृढवृतः कालनेमी प्रमथनु
हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवा इन्द्रजित्प्रयतामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी शरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमद्देवार्पणमस्तु।